श्रीकाली बगलामुखी च ललिता धूमावती भैरवी मातंगी भुवनेश्वरी च कमला श्रीवज्रवैरोचनी तारा पूर्वमहापदेन कथिता विद्या स्वयं शम्भुना लीलारूपमयी च देशदशधा बाला तु मां पातु सा श्यामां श्यामघनावभासरुचिरां नीलालकालङ्कृतां बिम्बोष्टिं बलशत्रुवन्दितपदां बालार्ककोटिप्रभां त्रासत्राणकृपाणमुण्डददितिं भक्ताय दानोद्यतां वन्दे सङ्कटनाशिनीं भगवतीं बालां स्वयं कालिकां ब्रह्मास्त्रां सुमुखीं बकारविभवां बालां बलाकिं निभां हस्तन्यस्तसमस्तवैरिरसना मन्ये दधानां गदां पीताम्भूषणगन्धमाल्यरुचिरां पीताम्बरानम्बरां वन्दे सङ्कटनाशिनीं भगवतीं बालां च बगलामुखीं बालार्कश्रुतिभस्करां त्रिनयनां मन्दस्मितां सन्मुखीं वामे पाशधनुर्धरां सुविभवां बाणं तथां दक्षिणे आरावारविराहिणीं परमयीं पद्मासने संस्थितां वन्दे सङ्कटनाशिनीं भगवतीं बालां स्वयं षोडशीं दीर्घकुचामुदग्रदशनां दुष्टच्छदां देवतां क्रव्यादां कुटिलेक्षणां च कुटिलां काकध्वजां चक्षुषां देवीं शूर्पकरां मलिं नवसनां तापिप्पलार्धाचितां बालां सङ्कटनाशिनीं भगवतीं ध्यायामि धूमावतीम् उद्यत्कोटिदिवाकरप्रतिभटां बालार्कभार्कपटां मालापुस्तकमापुशङ्कषधरां दैतेन्द्रमुण्डस्त्रजां पीनोत्तुङ्गपयोधरां त्रिनयनां ब्रह्मादिभिः संस्थितां बालां सङ्कटनाशिनीं भगवतीं श्रीभैरवीं धीमहि वीणावादनतत्परां त्रिनयनां मन्दस्मितां सन्मुखीं वामे पाशधनुर्धरां च निकरे बाणं तथा दक्षिणे पारापारविहारिणीं परमयीं ब्रह्मासने संस्थितां वन्दे सङ्कटनाशिनीं भगवतीं मातङ्गिनीं बालिका उद्यत्सूर्यनिभां च इन्दुमुकुटां मिन्दीवरे संस्थितां हस्ते चारुवराभयं च दधितीं पाशं तथा चाङ्कुशं चित्रालङ्कृतमस्तकां त्रिनयनां ब्रह्मादिभिः सेवितां वन्दे सङ्कटनाशिनीं च भुवने हेमादिबालां भजे देवीं काञ्चनसन्निभां त्रिनयनां फुल्लारविन्दस्थितां बिभ्राणां वरमज्वयुग्मभजजं हस्ते किरीटोज्ज्वलां प्रालेयाचलसन्निभैश्च करिभा राशिं च मानां सदा बालां सङ्कटनाशिनीं भगवतीं लक्ष्मीं भजे चेन्दिरां सच्छिन्नां स्वशिरो विकर्णकुटिलां वामे करे बिभ्रतिं तृप्तास्य स्वशिरजैश्चरुधिरे सन्तर्पयामिं सखीं सद्भक्ताय वरप्रदां निरतां प्रेतासनाध्यासिनीं बालां सङ्कटनाशिनीं भगवतीं श्रीछिन्नमस्तां भजे
उग्रामेकजटामनन्तसुखदां दुर्वालभाजामजां करते खड्गपालनीलकमलां हस्तैर्वहन्तीं शिवां कण्ठे मुण्डस्रजां करालवदनां कञ्जासने संस्थितां वन्दे सङ्कटनाशिनीं भगवतीं बालां स्वयं तारिणीं मुखे श्रीमातङ्गतदनु किल ताराचनयने तदङ्गरगा काली भ्रुकुटी सदने भैरवी परा कटोच्छिन्ना धूमावती जयकुचेन्दु कमलजा पदांशे ब्रह्मास्त्रा जयति कीलबाला दशीमयी विराजन्मन्दारद्रुम कुसुमहारस्तनत्तटी परित्रासत्राणास्फटिक गुटिका पुस्तकवरा गले रेखास्त्रितो गमन गति गीते कनिपुना सदा पीलाहाला जयति कीलबाला दशमयी इति श्रीमयूरतन्त्रे दशमयी बाला त्रिपुरसुन्दरी स्तोत्रं सम्पूर्णम्।